गणेशपुराणम् उपासनाखण्ड सप्तपञ्चाशत्तमोऽध्यायः। गणेशनामस्मरण प्रभावेण पापात्मना तन्तुवायेन भृशुण्डीरूपधारणम्। शक्रोवाच हन्तते कथयिष्यामि कथामेतां पुरातनीं यथा तेनापि सादृश्यं गणनाथस्य भक्तितः। दण्डकारण्यदेशेषु नगरे नन्दुराभिधे एककैवर्तको दुष्टो नाम्ना नामैव विश्रुतः। आबाल्याच्चौर्यनिरतो यौवने जारकर्मकृत् प्रत्यक्षं दृष्टिविगमात् भरते च शपत्यपि। शपथान् कुरुते मिथ्या परमहद्भेदकारकान् ततो निस्सारितो ग्राह्मात् द्यूतमद्यरतो यतः। लोकैर्बहिर्दूरतर गिरिकन्दरकानने स्थितकान्तयुतो मार्गे जगानपथिकान् बहून्। एवं बहुधनो जातो नानालङ्करणैः स्त्रियं भूषयामास ससुतां तोषयामास मायया। शस्त्रखड्गं च खेटं च पाषाणधनुरनुत्तमं दण्डं च भयतो लोहं वहन् पूर्णे महेशुधिं। वृक्षाग्रे कोट्टरे वापि स्थितो मारयते बहून्। नानाविधानि वस्तूनि वासांस्याभरणानि च गृहे सञ्चयति नीत्वा विक्रीणाति पुरान्तरे। यथेष्टं भजते नित्यं विषयान् मन्दिरे निजे। एवं पापसमाचारो हन्त्यरण्ये पशूनपि। एकदा कस्यचित् पृष्ठे धावितो योजनावधि स तु तस्मात् गतो दूरं स्खलित्वा पतितो भुवि। तत उत्थाय कष्टेन शनैः शनैर्ययो खलः अपश्यत् पथि गच्छन् स तीर्थं गणेश्वरं शुभम्। अकरोन्मज्जनं तत्र श्रममेव व्यपोहितं। ततो गच्छन् स्वविषयं ददर्श पथि मुद्गलं। जपन्तं गणनाथस्य मन्त्रं नाम समन्वितं खड्गमुद्यम्य निष्कोशं मुद्गलस्यान्तिकं ययो। कैवर्तको नामा हन्तुं कृतमतिस्तदा जगलुस्तस्य शस्त्राणि खड्गोऽपि दृढमुष्टितः। अन्यथा चाभवद्बुद्धिस्तस्य दुष्टस्य तत्क्षणात् द्विरदाननभक्तस्य मुद्गलस्य प्रभावतः। जहास मुनिमुख्योऽसौ दृष्ट्वा तं तु तथाविधं पप्रच्छ सम्यक् कस्माच्चस्त्राणि गलितानि ते। बद्धान्यपि च सर्वाणि पतितानि कुतो वद। इन्द्रोवाच गणेशतीर्थस्नानेन मुनिरालोकनेन च ज्ञानवैराग्ययुक्तो सावब्रवीन्मुद्गरुं वचः। कैवर्तक उवाच आश्चर्यं परमं मन्ये कुण्डस्नानेन मे मतिः। विपरीता भवद्ब्रह्मन् विशेषाद्दर्शनेन ते।
बाल्यात् प्रभृति मे दुष्टा बुद्धिपापरताभवत् असंख्यातानि पापानि कृतान्यद्यावधि प्रभो इदानीमेव निर्विण्णा मतिर्मे त्वत्प्रसादतः न दास्ये पुनरेतानि शस्त्राणि पतितानि मे कुरु मेऽनुग्रहं पूर्णम् उद्धरस्व भवार्णवात् साधो ह्यनुगृह्णन्ते दीनान् दुष्कृतिनोऽपि च न साधु सङ्गमक्वापि वृत्तदृष्टो महामुने यथा शेबदी सम्पर्को न धातुषु वृथा भवेत्। शक्रवाच एवमुक्तो मुद्गलोऽसौ तं जगाद कृपान्वितः शरणागतसंयागे स्मरन् दोषं विशेषतः। मुद्गलोवाच विधि प्रयुक्ते दानादौ नाधिकारोऽस्ति कुत्रचित् तथापि नाम जपं कथयामि प्रसादत गजाननस्य परमं सर्वसिद्धिकरं नृणां ततः प्रणाममकरोत् कैवर्तो मुद्गलं मुनिं गणेशाय नमः इति नाममन्त्रमुपदिशत् स्वयष्टिं रोपयामास पुरस्तस्य धरातले उवाच चैनं सम्प्रीत्य यवदागमनं मम तावज्जपस्व नामेदं यावद्यष्टिश्च साङ्कुर एकासनगतो वायो भक्ष एकाग्रमानसः सायं प्रातर्जलं देहि यष्टिमूले निरन्तरम्। शक्रवाच उपदिष्टो मुद्गलेन नामा कैवर्तकस्तदा निराशो जीविते तस्थौ तस्मिन्नन्तर्हिते मुनो एकासन गतोरण्ये जजाप नाम मन्त्रकं पुरोधाय मुनेर्यष्टे वृक्षच्छाया समाश्रितः निराहारो निरीहश्च जितेन्द्रिये गणो वशी एवं सहस्रवर्षान्ते सा यष्टि साङ्कुराभवत्। ततः प्रतीक्षामकरोन् मुनेरागमनस्य यः वल्मीकवेष्टिततनोर्लताजालसमन्वितः ततो मुनि मुद्गलोऽपि दैवाच्च देशमाययो सस्मार च तदा यष्टिं तं च कैवर्तकं यदा ददर्श भ्रममाणस्य साङ्कषं यष्टिमुत्तमं वल्मीकाक्रान्तदेहं च तं च कैवर्तकं मुनिः दुश्चरं मुनिभिः सर्वैरस्थितं तप उत्तमं लक्षितं नेत्रमात्रेण यतता मुनिना तदा उत्साद्य तस्य देहस्थं वल्मीकं मुनिसत्तमः मन्त्रितेन जलेनास्य निषेचाङ्गं च सर्वशः मन्त्रितेन जलेनास्य सिषेचाङ्गं च सर्वशः। सदैव दिव्यदेहं तं जगाद मुनिसत्तमः प्राप्तवन्तं गणेशस्य स्वारूप्यं करयोगतः द्विकरं प्रजपन्तं च नाम वैनायकं शुभम् उन्मीलिते तदा नेत्रे मुनिना बोधितस्तु सः तस्य नेत्रोद्भवे वह्निर्विद्युद्वद् गगनं गतः त्रिलोकीमुद्यतो दग्धुं मुनिना वारितो यतः सोऽपि तं मुनिमानम्य स्वगुरुं करुणायुतम् आलिलिङ्गमुदायुक्तस्तनयपितरं यथा
उपदिश्ये मुद्गलेन नाम कैवर्तकस्तदा वल्मीकात् पुनरुत्पन्नं माणयामास तं सुतं चकारनाम कर्मास्य मुद्गलो मुनिरादरात् भृशुण्डीति ततो नृप एकाक्षरं च मन्त्रं च तस्मै प्राहत् मुद्गल वराणस्मै ददौ पश्चात् भवत्वं मुनिसत्तमः इन्द्रादिदेवगन्धर्वैः सिद्धैरर्च्य तमो भव यथा गजाननो देवो ध्यातो दृष्टो घनाशनः तथा हि त्वमपि मुने भ्रूशुण्डी प्रथितो भव यस्य ते दर्शनं स्यात्स कृतकृत्यं भवेन्नर आयुश्च कल्पलक्षं ते भविता मम वाक्यतः एवं बहुविधा तस्मै वराण्यच्छति मुद्गले ययोरिन्द्रादयो द्रष्टुं मुनयो नारदादयः ओचुस्तं प्रणिपत्यैव भ्रूशुण्डे तव दर्शनात् सार्थकं जन्मनो विद्या पितरौ च तपोयशः त्वमेव गणनाथोऽसि पूजनीयोऽसि नो मुने स तु सम्पूज्यवान् सर्वान् प्रणम्य च विसृज्य च पुनः पद्मासनगतो जजापैकाक्षरं मणुं पुरोमूर्तिं प्रतिष्ठाप्य गणेशस्य मनोहराम् उपचारे षोडशभिर् अपूज दिने दिने आश्रमश्च बभूवापि सरोवृक्षलतादिभिः त्यक्तवैरे सिंहमृगैः नकुलैर्भुजगोत्तमैः ततो वर्षशतस्यान्ते प्रसन्नो भूद्गजाननः उवाच मत्स्वरूपस्त्वं किमर्थं तपसे तपः कृतकृत्योऽसि सायुज्यम् आयुषोऽन्ते च लप्स्यसे इदं क्षेत्र सुविख्यातं नामलेति भविष्यति अनुष्ठान कृतमत्र नानासिद्धिप्रदं नृणाम् मन्मूर्तिदर्शनादत्र न पुनर्जन्म भाग् भवेत् अपुत्रश्च लभेत् पुत्रान् विद्यार्थी ज्ञानमाप्नुयात् शक्रवाच इति ते कथितं सर्वं शूरसेन नृपोत्तम यत्त्वया परिपृष्टं मे किमन्यच्छ्रोतुमिच्छसि यत्त्वया परिपृष्टं मे किमन्यच्छ्रोतुमिच्छसि इति श्रीगणेशपुराणे फासनाखण्डे भ्रूशुण्ड्युपाख्यानं नाम 57तमोऽध्यायः।